शीर्याय नमः ऊर्ध्याय वत्सन्याय नमः स्रोतस्याय जीव्याय नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय परजाय नमः मध्यमाय भगल्भाय नमः जघन्याय बुद्ध्याय नमः सौभ्याय पुनर्याय नमः याम्याय दक्षेम्याय नमः उर्वर्याय दखल्याय नमः श्लोक्याय रावसान्याय नमः वन्याय कक्षाय नमः श्रवाय प्रतिश्रवाय नमः आशुतेनाय दाशरथाय नमः शूराय जावभिन्नते नमः धर्मिणे च पदोधने च नमः बिल्विने च कवचने च नमः श्रुताय च श्रुतसेनाय च दुभ्याय च हरण्याय च नमः दृष्टवे च प्रमथाय च नमः भूताय च प्रहिताय च नमः लिङ्गिने च सुगमने च नमः तीक्ष्णे च वेदायतने च नमः स्वायुधाय च सुधर्मने च नमः श्रुत्याय च पत्याय नमः काट्याय च नीत्याय नमः सूद्याय च सरस्याय च नमः नाद्याय च वैशन्ताय नमः कूप्याय च वट्याय नमः वर्ष्याय च वर्ष्याय च नमः मेघ्याय च विद्युत्याय च नमः इंद्रियाय च तप्याय नमः वात्याय च रेष्म्याय च नमः वास्तव्याय च वास्तुवाय च शिवाय च शिवतराय च नमस्तीत्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च दात्याय च नमः शिष्याय च धेन्याय च नमः सिगत्याय च प्रभाख्याय च नमः इन्द्रियाय च प्रभत्याय च नमः नीलमंधाय च क्षेनाय च वर्गवर्धिने च पुलस्तये